चरस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अजनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्दं विश्वशम्भवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो नित्यावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ददगं शिलाभिस्तुलं भत्या कोशसन्निभम् तस्यान्ते सुषिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाक्षिर्विश्वतोमुखः सोऽग्रभुग्विभजन्तिस्तन्नाहार मजरः कविः त्र्यगोर्ध्वमदस्याजेरस्मजस्तस्य सन्दका सन्धापयति स्वन्देहमापात् तदलमस्तकः तस्य मध्ये वन्यसिका अनीजोऽध्वा व्यवस्थितः नीलतो यदमध्यस्त्राद्विज्जुल्लेके वभास्वरा नीवारशोकवत्तन्वी पीताभा स्वत्यनोपमा तस्याः मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः सह जिष्येन्द्र सोऽक्षरः परमस्वराट् ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तः सरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं ददाप आपो ज्योतिरसोऽमृतं ब्रह्म भूद्भुवः सुवरो विष्णोर्नुगं वीर्याणि प्रबोधं यः पार्थिवानि विममे रजागुंसे यो अस्कभाजदुत्तरगं सदस्थं विचक्रमाणस्त्रेधोरुगाजो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोस्नप्त्रेस्त विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवे तथा वाराही चैव चेन्द्राणि चामुण्डा सप्तमातृका महाकाली महालक्ष्मी महासरस्वती मनमजे माता स्वरूपिणे चूडात्मिका देवताजे नमः नमश्चण्डिका माता देवताजे नमः शरणारविन्दयोः वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि।